शुक्लं ब्रह्मविचारसारपरमम् आद्यं जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यन्धकं रापहां हस्ते स्फाटिकमालिकं विदधते पद्मासने संस्थितं वन्दे तं परमेश्वरीं भगवतीं बुद्धिं प्रदं शारदां। नमो नमः। ओम केंद्रीय संस्कृत विश्वविद्यालय श्री महाराजा रणवीर सिंह परिसरस्य छात्रः अस्मि। मम नाम अमरकांत प्रधान। मम अनुक्रमांक 60। ओम शिक्षाशास्त्री चतुर्थसत्रार्धस्य छात्रः अस्मि। मम विषय अस्ति चतुर्थपत्रं मूल्यशिक्षाः। मूल्यशिक्षायाः सूचना अधिकारः RTI इति विषये उपस्थापयामि। सूचना अधिकारः अधिनियमः RTI 2005 तमे वर्षे 12 अक्टोबर दिनाङ्के आरब्धः। अयं नियमः प्रत्येकं भारतीयाः मौलिक अधिकार एव अस्ति। एतेन कोऽपि जनः सर्वकारात् प्रश्नं पृच्छितुं शक्नोति। येन प्रशासनेन पारदर्शिता भवति। द्वितीय नंबर का सूचना प्राप्तुं शक्यते। व्हाट कैन यू आस्क? सर्वकारीय निर्णयानां कारणानि, व्ययस्य एक्सपेन्स विवरणम्, अभिलेखानां रेकॉर्ड्स प्रतिलिपयोः, सर्वकारीय कार्यस्य निरीक्षणम्, आवेदनस्य पद्धतोः, हाउ टू अप्लाई। RTI आवेदनस्य पद्धति अतीव सरला अस्ति। कोऽपि नागरिकः हस्तेन लिखितं साधारणं प्रार्थनापत्रं दत्त्वा सूचना प्राप्तुं शक्नोति। अस्य कृते केवलं 10 रूप्यकाणि शुल्कं निश्चितम् अस्ति, परन्तु निर्धारितानां BPL कृते एतत् सर्वथा निःशुल्कः वर्तते। एतत् आवेदनं संबंधित विभागीय लोकसूचना अधिकारी PIO इत्यस्मै प्रेषणीयं भवति। चतुर्थ, कालसीमा टाइम लिमिट। RTI इत्यस्य कालसीमा अतीव स्पष्टा अस्ति। सामान्यतः 30 दिनेषु सूचना लभ्यते, किन्तु सहायक अधिकारिणः प्रकरणे 35 दिनानि भवन्ति। यदि विषय कस्यचित् जीवनरक्षणेन सह सम्बन्धः अस्ति तर्हि केवलं 48 घण्टासु सूचनादानम् अनिवार्यम् अस्ति। 5 नंबर अपील व्यवस्था अप्लाई सिस्टम। यदि सूचना न लभ्यते तर्हि द्विस्तरीय अपील व्यवस्था अस्ति। प्रथमं 30 दिनानां प्रतीक्षायाः परं वरिष्ठ अधिकारिणे फर्स्ट अपील आवेदनं कर्तुं शक्यते। यदि तत्रापि समाधानं न भवति तर्हि सूचना आयोगे CIC या SIC द्वितीय अपील कर्तुं शक्यते। 6 नंबर दण्डविधानं पेनाल्टी। यदि अधिकारी विना कारणं विलम्बं करोति तर्हि तस्य उपरि 250 रूप्यकाणि प्रतिदहनम्, अधिकतम 25,000 रूप्यकाणि दण्डः भवितुं शक्नोति। अस्तु तर्हि पुनः मिलामः। धन्यवादः।